सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सदाचरणमेव जीवनं। जीवनं नाम किम् इति ज्ञातुम् इच्छन् कश्चन सर्वत्र अटितवान्। एकैकः एकविधम् आशयं प्रकाशयति। तेषु किं ग्राह्यं किं च अग्राह्यम् इति न अवगतं तेन। सर्वत्र परिभ्रमन् सः एकम् अरण्यं प्राविशत्। तत्र कश्चन शुकः तेन दृष्टः। सः शुकम् अपृच्छत्, जीवनं नाम किम् इति। तदा शुकः अवदत्, मधुरवचनानां कथनं, सन्तोषेण स्थितिश्च जीवनं नाम इति। कश्चन हरिणः तेन दृष्टः। हरिणमपि सः तमेव प्रश्नम् अपृच्छत्। तदा हरिणः अवदत्, जीवनं नाम धावनम्, अन्नार्थम् आश्रयार्थं जलार्थं च धावनम्, आत्मरक्षणार्थम् अपि धावनमेव शरणम् इति। अग्रे गतः सः शशं दृष्ट्वा जीवनं नाम किम् इति अपृच्छत्। तदा शशः अवदत्, जीवनं नाम सङ्घर्षः इति। ततः अग्रे तेन नदी काचित् दृष्टा। जीवनविषये तेन पृष्टा नदी अवदत्, जीवनं नाम प्रवहणं, समृद्धिकल्पनं, स्वच्छतापरिरक्षणं च जीवनम् इति। कञ्चित् वृक्षमपि सः अपृच्छत्। वृक्षः अवदत्, परोपकारः एव जीवनम्, अन्यस्मै यावत् दीयेत तावत् सार्थक्यम्। एकं बीजमपि सः एतमेव प्रश्नम् अपृच्छत्। तदा बीजम् अवदत्, सत्त्वयुक्तता विकासश्च जीवनम् इति। तावता तेन कश्चन उलूकः दृष्टः। तेन पृष्टः उलूकः अवदत्, जीवनं नाम निगूढता। अग्रे गतेन तेन जनेन कश्चन सन्न्यासी दृष्टः। आत्मना श्रुतानि विविधानि मतानि श्रावयित्वा सः जनः अवदत्, जीवनं नाम किम् इति एतावता अपि मया न अवगतम्। एकैकः अपि एकैकविधम् आशयं प्रकटयति इति। तदा सः सन्न्यासी अवदत्, भोः, भवतः एषा जिज्ञासा तु श्लाघ्या एव। किन्तु अन्वेषणेन एव यदि वर्षाणि यापितानि भवेयुः तर्हि उत्तमं जीवनं यापयितुम् अवसरं क्व प्राप्नुयात् भवान्? अतः आदौ उत्तमं जीवनं कुरु, तदेव मुख्यं। सदाचरणमेव जीवनम् इति।